शुक्लां ब्रह्मविचारसारपरमा माद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीं अभयदां जड्यन्धकारापहां हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिं प्रदां शारदाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वाहायै सुधायै नित्यमेव नमो नमः। नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः शङ्करशरणाय च नमः शङ्करशरणाय च। पुराणपुरुषोत्तम भगवान् को जय हो। ॐ मन्दारमाला कुलितालकायै कपालमालान्वितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवाय च नमः शिवाय। ॐ नमो नारायणाय। अथैकोनत्रिंशोत्सवः सुत उवाच अथातः सम्प्रवक्ष्यामि नागेशाख्यं परात्मनः ज्योतिरूपं यतः जातं परं लिङ्गमुत्तमं। दारुका राक्षसी काचित् पार्वती वरदर्पिता दारुकस्य पतिस्तस्या बभूव बलवत्तरः। बहुभिः राक्षसैस्तत्र चकार कदनं सतां यज्ञध्वंसं च लोकानां धर्मध्वंसं तदा करोत्। पश्चिमे सागरे तस्य वनं सर्वसमृद्धिमते योजनानां षोडशभिर्विस्तृतं सर्वतो दिशं। दारुका स्वविलासार्थं यत्र गच्छति तद्वनं भूम्या चत्तारुभिस्तत्र सर्वोपकरणैर्युतं। दारुकायै ददौ देवी तद्वनस्यावलोकनं प्रयाति तद्वनं सा हि पत्या सह यदृच्छया तत्र स्थित्वा तदा सोऽपि सर्वेषां च भयं ददौ। दारुको राक्षसः पत्न्या तया दारुकया सह ते सर्वे पीडिता लोका और्वस्य शरणं ययुः नत्वा प्रीत्या विशेषेण तमोचूर्णतमस्तकाः। लोका ऊचुः महर्षे शरणं देहि नो चेत् दुष्टैः समारिता सर्वं कर्तुं समर्थोऽसि तेजसा दीप्तिमानसि। पृथिव्यां न वर्तते कश्चित् त्वां विना शरणं च न यामो यस्य समीपे तु स्थित्वा सुखमवाप्नुमः। त्वां दृष्ट्वा राक्षसाः सर्वे पलायन्ते विदूरतः त्वयि शैवं सदास्तेजो विभाति ज्वलनो यथा। श्रुत उवाच इत्येवं प्रार्थितो लोकैरौरवो हि मुनिसत्तमः शोचमानः शरण्यश्च रक्षायै वचो ब्रवीते। औरव उवाच पृथिव्यां यदि रक्षांसि सुरवै प्राणिनस्तदा स्वयं प्राणिर्वियुज्येयुः राक्षसा बलवत्तराः। यदा यज्ञाश्च हन्येरंस्तदा प्राणिर्वियोजिताः भवन्तु राक्षसाः सर्वे सत्यमे तन्मयोच्यते। श्रुत उवाच इत्युक्त्वा वचनं तेभ्यः समाश्वास्य प्रदा पुनः तपश्चकार विविधमौरवो लोकसुखावः। देवस्तथा ते विज्ञाय शापस्य कारणं हि तत् युद्धाय च समुद्योगं चक्रुदेवारिभिः सह सर्वैश्चैव प्रयत्नैश्च नानायुधधरासुरा सर्वे सक्रादयस्तत्र युद्धार्थं समुपागताः। तान् दृष्ट्वा राक्षसाः तत्र विचारे तत्परा पुनः बभूवुस्तेऽखिला दुष्टा मिथो ये यत्र संस्थिताः। राक्षसा ऊचुः किं कर्तव्यं क्व गन्तव्यं सङ्कटं समुपागताः। युध्यते म्रियते चैव युध्यते न विहन्यते तथैव स्थीयते चेदवै भक्ष्यते किं परस्परं दुःखं सर्वथा जातं क एनं विनिवारयेत्। श्रुत उवाच विचारेति तते तत्र दारुकाद्याश्च राक्षसाः उपायं न विजानन्तो दुःखं प्राप्ता सदा हि वै। दारुका राक्षसी चापि ज्ञात्वा दुःखं समागतं भवान्यास्तवरन्तं च कथयामास सा तदा। दारुकोवाच मया ह्याराधिता
पूर्वं भवपत्नी परं ददौ वनं गच्छ निजैः सार्धं यत्र गन्तुं त्वमिच्छसि तद्वरसमया प्राप्तः कथं दुःखं विसह्यते जलं वनं च नीत्वा वै सुखं तेयं तु राक्षसैः सुतोवाच तस्यास्तद्वचनं श्रुत्वा राक्षस्यार्थसमागताः ऊचुः सर्वमितस्ते राक्षसा निर्भयास्तदा धन्येयं कृतकृत्येयं राज्या वै विजीविता स्वयं नत्वा तस्यैत तत्सर्वं कथयामासुरादरात् यदि गन्तुम् अवेत्सक्तिर्गम्यतां किं विचार्यते तत्र गत्वा जले देवी सुखं स्थास्याम नित्यश एतस्मिन्नन्तरे लोका देवी सार्धं समागताः युद्धाय विविधैर्दुःखैः पीडिता राक्षसैः पुरा पीडिताश्च तथा तस्या भवान्या बलमाश्रिताः समग्रं नगरं नीत्वा जलस्थल समन्वितं जय जयतेभ्यस्तु स्तुतिमुच्चार्य राक्षसी ततः उड्डीयनं कृत्वा सपक्षो गिरिराड्यथा समुद्रस्य च मध्ये सा संस्थिता निर्भया तदा सकलैः परिवारैश्च मुमुदेति शिवानुगा तत्र सिन्धौ च ते स्थित्वा नगरे च विलासिनः राक्षसाश्च सुखं प्रापुर्निर्भयाश्च निर्जपिजहृरे राक्षसाश्च पृथिव्यां वै नाजग्मुश्च कदाचन मुनेः शापभयादेव बभ्रमुस्ते जले तदा नौ सुसितान्नरान्येत्वा नगरे तत्र तांस्तदा शिक्षे पूर्वबन्धनागारे काश्चित् जग्नुस्तदा हिते यथा पुनः पीडां चक्रुस्ते राक्षसास्तदा तत्र स्थिता भवान्याश्च वरदानाश्च निर्भया यथा पूर्वं स्थले लोके भयं चासीन्निरन्तरं तथा भयं जले तेषामासीन्नित्यं मुनीश्वरा कदाचित् राक्षसी सा च निःसृता नगराज्जले रुद्ध्वा मार्गं स्थिता लोकपीडार्थं तरणौ चैः एतस्मिन्नन्तरे तत्र नाभू बहुतरा शुभा आगता बहुधा तत्र सर्वतो लोकसंवृताः तानावस्था दृष्ट्वा हर्षं सम्प्राप्य राक्षसाः द्रुतं गत्वा हि तत्र स्थानभीगसन्दध्रिरे खलाः आजग्मुरुनगरं ते च तानादाय महाबलाः शिक्षिपुरबन्धनागारे बद्ध्वा हि निकटैर्दृढैः बद्धस्ते निकटैर्लोकाः संस्थिता बन्धनालये अतीव दुःखमाजग्मुरभर्षितास्ते मुहुर्मुहुः तेषां मध्ये च योधीश सवैश्च सुप्रियाविदः शिवप्रियः शुभाचारः शैवस्तासित् सदातनः विना च शिवपूजां वै न तिष्ठति कदाचन सर्वथा शिवधर्मा हि भस्मरुद्राक्षभूषण यदि पूजा न जाता चेन्न भुनक्ति तदा तु सः अतस्तत्रापि वैश्योऽसौ चकार शिवपूजनं कारागृहगतः सोऽपि बहुशः शिक्षयत् तदा शिवमन्त्रं च पूजां च पार्थिवीं ऋषिसत्तमः ते सर्वे च तदा तत्र शिवपूजां स्वकामदां चक्रिरे विधिवत्तत्र यथा दृष्टं यथा श्रुतं केचित् तत्र स्थिता ध्याने बद्ध्वासनमनुतमं मानसीं शिवपूजां च केचित् सकृन्मुदान्विता तदाधीशेन तत्रैव प्रत्यक्षं शिवपूजनं कृतं च पार्थिवस्यैव विधानेन मुनीश्वरा अन्ये च येन जानन्ति विधानं स्मरणं परं नमः शिवाय मन्त्रेण ध्यायन्तः शङ्करं सुता सुप्रियो नाम यस्तासिद वैश्यवर्य शिवप्रिय ध्यायं समनसा तत्र चकार शिवपूजनं यथोक्तरूपी सम्भुश्च प्रत्यक्षं सर्वमादते सोऽपि स्वयं न जानाति गृह्यते न शिवेन वै एवं च क्रियमाणस्य वैश्यस्य शिवपूजनं मेतेयोस्तत्र षड्मासा निर्विघ्नेन मुनीश्वरातः परं च यज्जातं चरित्रं शशिमौलिनः तत्र ध्वमृषे श्रेष्ठा सावधानेन चेतसा ददे श्रीशिवमहाप्राणचतुर्थं कोटिरुद्रसवितां नागेश्वर ज्योतिर्लिङ्गमात्मे दारुका वनराक्षसोपद्रववर्णनं नामैकोनत्रिंशत्पारायण श्रीहरये नमः मन्दारमाला कुलितालकायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अथ त्रिंशोत्सवः सुत उवाच कदाचित् सेवकस्तस्य राक्षसस्य दुरात्मना तदग्रे सुन्दरं रूपं शङ्करस्य तदर्शः तस्मै निवेदितं राज्ञे राक्षसानं यथार्थकं सर्वं तच्चरितं तेन सकौतुकमथाद्भुतं राजापि तत्र चागत्य राक्षसानां सदारुकविह्वलसबलशीघ्रं पर्यपृच्छच्च तं शिवं दारुकोवाच किं ध्यायसि हि वैश्य त्वं सत्यं वद ममाग्रतः एवं सत्यनमृत्युस्ते मम वाक्यं च नान्यथा श्रुत उवाच तेनोक्तं च न जानामि तच्छ्रुत्वा कुपितः सवै राक्षसान् प्रेरयामास हन्यतां राक्षसायं तदुक्तास्ते तदा हन्तुं नानायुधधरा गता द्रुतं तं वैश्य शार्दूलं शङ्करासक्तचेतसं तानागतांस्तदा दृष्ट्वा भयविस्त्रस्तलोचनः शिवं सस्मार सुप्रेत्या तन्नामानि जगौ मुहुः वैश्यपतिरुवाच पाहि शङ्कर देवे स पाहि
शिवेति च दुष्टादस्मात्र लोके स खलहन भक्तवत्सल सर्वस्वं च भवानद्य मम देव त्वमेव हि त्वदधीनस्त्वदीयोऽहं तत्प्राणः सर्वदा प्रभुसुतो वासिति सम्प्रार्थितः सम्भ्रुर्विवरान् निर्गतः सदा भवानेनोक्तमेनाथ चतुर्द्वारयुतेन च मध्ये ज्योतिस्वयरूपं च शिवरूपं तदद्भुतं परिवारसमायुक्तं दृष्ट्वा च पूजयत् सबैः पूजितः स तदा सम्मुः प्रसन्नो ह्यभवत् स्वयम् अस्त्रं पाश्वतं नाम दत्त्वा राक्षसपुङ्गवान् जगानसोपकरणां तान् सर्वान् सगणान् द्रुतम् अरक्षच्च सुभक्तं मयि दुष्टः स हि शङ्कर सर्वांस्तां तदा हत्वा वरं प्रादाद्वनस्य च अत्यद्भूतकरः सम्मुस्वलीलात्तसुविग्रहम् अस्मिन् वने सदा वर्णधर्मा वै सम्भवन्तु च ब्राह्मणक्षत्रियभिषां शूद्राणां हि तथैव च भवन्त्वत्र मुनिश्रेष्ठास्तामसान् कदाचन शिवधर्मप्रवक्तारः शिवधर्मप्रवर्तकाः श्रुतौ वाचे तस्मिन् समये सा वे राक्षसी दारुका भया देव्याः स्तुतिं चकार चौ पार्वत्यादिनमानसा प्रसन्ना च तदा देवी किं करोमीत्युवाच हि साप्युवाच पुनस्तत्र वं सुमे रक्षतां त्वया रक्षयिष्यामि ते एवं स्वं सत्यं च कथ्यते मया इत्युक्त्वा च शिवेनैव विग्रहं साकचकारः शिवोऽपि कुपितां देवीं दृष्ट्वा वरवसः प्रभु प्रत्युवाच सुव्रता यथेच्छसि तथा कुरु श्रुतौवाच इति श्रुतवचस्तस्य स्वपते शङ्कर च वै सुप्रसन्ना विहस्यासु पार्वती वाक्यमब्रवीत् पार्वत्योवाच भवदीयं वचस्तथ्यं युगान्ते सम्भविष्यति तावच्च तामसे श्रेष्ठिर्भवत्विति मतं मम अन्यथा प्रलयः स्याद् वै सत्यमेव हृतं शिवप्रमाणीक्रियतां नाथ त्वदीयास्मितोदाश्रया इयं च दारुका देवी राक्षसी शक्तिका मम बलिष्ठा राक्षसीनां च रक्षुराज्यं प्रशास्तु च इमां राक्षसपत्न्यस्तु प्रसविष्यन्ति पुत्रकान् ते सर्वे मिलितास्तैव वने वासाय मे मताः श्रुतौवाच इत्येव मन्त्रं श्रुत्वा पार्वत्या स्वस्त्रिया प्रभुः प्रसन्नमानसो भूत्वा शङ्करो वाक्यमब्रवीत् शङ्करोवाच इति ब्रवीषि त्वं दैते शृणु मद्वचनं प्रिये स्थास्याम्यस्मिन् वने प्रीत्या भक्तानां पालनाय च अत्र मे वर्णधर्मस्थो दर्शनं प्रेति संयुतं करिष्यति च यो वै स चक्रवर्ती भविष्यति अन्यथा कालीपर्याये सत्यस्यादुनिर्पेश्वरः महासेनयुतो यो वै वीरसेनेति वे श्रुतः समे भक्त्यातिविक्रान्तो दर्शनं मे करिष्यति दर्शनं मे सकृत्वैव चक्रवर्ती भविष्यति श्रुतौवाच इत्येवं दम्पती तौ च कृत्वा हास्यं परस्परं स्थितौ तत्र स्वयं साक्षात् महोतीकारकौ द्विजाः ज्योतिर्लिङ्गस्वरूपो हि नाम्ना नागेश्वरः शिवनागेश्वरी शिवा देवी बभूवत् सतां प्रियौ ऋषयौचुः वीरसेन कथं तत्र यास्यते दारुका वने कथमर्चयिष्यति शिवं त्वं तत् वद महामते श्रुतौवाच निशते सुन्दरे देशे क्षत्रियाणां कुले ततः महासेनसुतो वीरसेनस्तैव शिवप्रियः पार्थिवे सार्चनं कृत्वा तपः परमदुष्करं चकार वीरसेनो वै वर्षाणं द्वादशावधि ततः प्रसन्नुदेवेश प्रत्यक्षं प्राह शङ्करः काष्ठश्च मत्सिकां कृत्वा त्रपुधातु विलेपनं विधाय योगमायां च दास्यामि वीरसेनकः तां गृहीत्वा प्रविशेनं निर्विशः व्रजाधुना ततस्त्वं तत्र गत्वा च विवरे च कृते मया प्रविश्य च तदा पूजां कृत्वा नागेश्वरस्य च ततः पार्श्वतं प्राप्य हत्वा च राक्षसी मुखं मयि दृष्टे तदा किञ्चित् न्यूनं तेन भविष्यति पार्वत्या सबलं चैव सम्पूर्णं वै भविष्यति अन्ये तम्लेक्षरूपा वै भविष्यन्ति वने शुभाः इत्युक्त्वा शङ्करस्तत्र वीरसेनं हि दुःखा कृत्वा कृपां च महतीं तत्रैवान्तर्ददे प्रभुः इति दत्तवरः स्वपि शिवेन परमात्मना सक्तः सर्वं तदा कर्तुं सम्बभूवन संशयः एवं नागेश्वरो देव उत्पन्नो ज्योतिषां पतिः लिङ्गरूपस्त्रिलोकस्य सर्वकामप्रदः सदा एतद्यः शृणुयात् नित्यं नागेश्वर भवमादरात् सर्वान् कामान् याद्धीमान् पातकनाशन सर्वान् कामान् याद्धीमान् महापातकनाशनात् जय श्री शिव महापुराण चतुर्थ्यां कोटिरुद्र संहितायां नागेश्वर ज्योतिर्लिङ्गोद्भव महात्म्यवर्णनं नाम त्रिंशपारायण श्रीहरे नमः मन्दारमाला कुलितालकाय कपालमालाङ्कितशेखराय दिव्याम्बराय तदिगम्बराय नमः शिवाय च नमः शिवाय शाम्ब सदाशिव भगवान् गुजयो जय श्रीरामथैकत्रिं सोत्सवः श्रुतौ वाचतः परं प्रवक्ष्यामि लिङ्गं रामेश्वराविदम् उत्पन्नं च यथा पूर्वं ऋषय श्रुतादरात् पुरा विश्वं पृथिव्यां चावतार सतां प्रिया तत्र सीता हृता विप्रा रावणेनोरुमायिना प्रापिता स्वगृहं सा हि लङ्कायां जनकात्मजा अन्वेषणपरस्तस्य किष्किन्धाख्यां पुरीमगात् सुग्रीवहितकृत भूत्वा बालिनं सञ्जगानः
तत्र स्थित्वा कियत्कालं तदन्वेषणतत्परः सुग्रीवाद्रिलक्ष्मणेन विचारं कृतवान् स वै कपिं सम्प्रेषयामास चतुर्दिक्षु नृपात्मजः हनुमत्प्रमुखान् रामस्तदन्वेषणहेतवे अथ ज्ञात्वा अद्गतां लङ्कां सीतां कपिवराननाद सीताचूडामणिं प्राप्य मुमुदे श्रुतिराघव कप सकपीसस्तदा रामो लक्ष्मणेन युतो द्विजा सुग्रीवप्रमुखैर्पुण्यैर्मानैर्बलवत्तरैः पद्मैरष्टादशाख्यैश्च ययौ तीरं पयोनिधे दक्षिणे सागरे यो वै दृश्यते लवणाकरः तत्रागत्य स्वयं रामो लीलायां संसितो स्तः वानरैः विमानस्तु लक्ष्मणेन शिवप्रिया हा जानकी कुतो याता कदाचियं मिलिष्यति अगाधः सागरस्यैवातार्या सेना च वानरी राक्षसो गिरिधरता च महाबलपराक्रम लङ्काख्यो दुर्गमो दुर्गा इन्द्रजित्तनयोस्य वै इत्येवं च विचार्यैव तटे स्थित्वा स लक्ष्मणः आश्वासितो वनौ हुकुभिरङ्गदादिपुरसरे एतस्मिन्नन्तरे तत्र राघव शैव सत्तमः उवाच भ्रातरं प्रेत्या जलार्थे लक्ष्मणाविदं श्रीरामुवाच भ्रातरलक्ष्मणवीरेसाहं जलार्थे पिपासितः तदा नय द्रुतं पातो वानरैक्यैश्चिदेवैः श्रुतोवाच तत्रुत्वा वानरस्तत्र यधावन्तदिशो दश नीत्वा जलं च ते प्रोचो प्रणिपत्य पुरस्थितः वानरावचो जलं च गृह्यतां स्वामिन्नानीतं तत्त्वदाज्ञया महोत्तमं च सुस्वादु शीतलं प्राणतर्पणं श्रुतोवाच सुप्रसन्नतरो भूत्वा कृपादृष्टविलोक्यतान् तत्रुत्वा रामचन्द्रोऽसौ स्वयं जग्राह तज्जलं सैव तज्जलं नीत्वा पातुमारब्धवान् यदा तदा स्मरणं जातं इत्थमस्य शिवेच्छया न कृतं दर्शनं सम्मुर्गृह्यते च जलं कथं स्वस्वामिनः परेश च सर्वानन्दप्रदश्च वै इत्युक्त्वा च जलं पीतं तदा रघुवरेण च पश्चात् च पार्थिवीं पूजां चकार रघुनन्दन आवाहनादिकं सैव उपचारन् प्रकल्प्य वै विधिवत् षोडशम्प्रीत्या देवमानर्थशङ्करं प्रणिपातैस्तवैर्दिभ्यैः शिवं सन्तोष्य यत्नतः प्रार्थयामास सद्भक्त्या स रामः शङ्करमुदा श्रीरामुवाच स्वामिन् महादेव सर्वदा भक्तवत्सलः पाहि मां शरणापन्नं त्वद्भक्तं दीनमानसम् एतज्जालमगाधं च भवतारणवावडाख्यो महावीरो राक्षसो बलवत्तरः वानराणां बलमिहेतच्चञ्चलं युद्धसाधनं मम कार्यं कथं सिद्धं भविष्यति प्रियाप्तये तस्मिन् देव त्वया कार्यं सहायं मम सुव्रत सहायं ते विना नाथ मम कार्यं हि दुर्लभं तदीयो रावणोऽपि दुर्जय सर्वथाखिलैः त्वदत्तवरदृप्तश्च महावीरस्त्रिलोकजित् अप्यहं तव दासोऽस्मि त्वदधीनश्च सर्वथा विचारेति त्वया कार्यपक्षपात सदाशिवसुतोवाच इत्येवं स च सम्प्रार्थ्य नमस्कृत्य पुनः पुनः तदा जयदयत्युच्चैरुद्घोषैः शङ्करेति तैते स्तुत्वा शिवं तत्र मन्त्रध्यानपरायणः पुनः पूजां ततः कृत्वा स्वाम्यग्रे सननर्थः प्रेम विक्लिन्न हृदयो गलनादं यदा करुद् तदा च शङ्करो देवः सुप्रसन्नो बभूवः साङ्गः सपरिवारस्य ज्योतिरूपो महेश्वर यथोक्तरूपममलं कृत्वा वीरभवद्रुतं तथा सन्तुष्टहृदयो रामभक्त्यै महेश्वर शिवमस्तु वरं ब्रूहि रामेति स तदा ब्रवीते तद्रूपं च तदा दृष्ट्वा सर्वे पूतास्ततः स्वयं कृतवान् राघवः पूजां शिवधर्मपरायणः स्तुतिं च विविधां कृत्वा प्रणिपत्य शिवं मुदा जयं च प्रार्थयामास रावणादौ तदात्मनः ततः प्रसन्नहृदयो रामभक्त्या महेश्वर जयो स्तुते महाराज प्रीत्या स पुनरब्रवीत् शिवदत्तं जयं प्राप्य ह्यनुज्ञां समवाप्य च पुनः स प्रार्थयामास साञ्जलिर्नतमस्तकः श्रीरामोवाच त्वयास्तेयं यः स्वामी लोकानां पावनाय च परेषामुपकारार्थं यदि तुष्टोऽसि शङ्करसुतोवाच इत्युक्तस्तु शिवस्तत्र लिङ्गरूपो भवत् तदा रामेश्वरस्य नाम्ना वै प्रसिद्धो जगतीतले रामस्तु तत्प्रभावाद् वै सिन्धुमुत्तीर्यताञ्जसा रावणादिनय हत्यासु राक्षसान् प्रापतां प्रियं रामेश्वरस्य महिमात् भूतभुवि चातुलः भुक्तिमुक्तिप्रदश्चैव सर्वदा भक्तकामदः दिव्यगङ्गाजलेनैव स्नापयिष्यति यत् शिवं रामेश्वरं च सद्भक्त्या सजीवन्मुक्त एव हि इह भुक्त्वा किलान् भोगन् देवानं दुर्लभानपि अन्ते प्राप्य परं ज्ञानं कैवल्यं प्राप्नुयात् ध्रुवम् इति वश्च समाख्यातं ज्योतिर्लिङ्गं शिवस्य तु रामेश्वरविदं दिव्यं शृण्वतां पापहारकं यदे श्री शिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितां रामेश्वरमाहात्म्यवर्णनं नामैकत्रिंशत्पारायण श्रीहरे नमः मन्दारमाला कुलितालकायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय तद्वात्रिंशोत्सवः सुतोवाच अतः परं स गुस्मेचं ज्योतिर्लिङ्गमुदारितं तस्यैव च सुमाहात्म्यं
श्रूयतामृषि सत्तमः दक्षिणस्यां दिशि श्रेष्ठो गिरिर्देवेति संज्ञकः महाशोभानुतो नित्यं राजतेऽद्भुतदर्शनः तस्यैव निकटे कश्चिद् भारद्वाजकुलोद्भवः सुधर्मा नाम विप्रसन्नेव सद्ब्रह्मवेत्तमः तस्य प्रिया सुदेहा च शिवधर्मपरायणः पतिसेवपरा नित्यं गृहकर्म विचक्षणः सुधर्मा च द्विजः श्रेष्ठो देवतातिथिपूजकः वेदमार्गपरो नित्यम् अग्निसेवपरायणः त्रिकालसन्ध्ययुक्तः सूर्यरूपसमद्युतिः शिष्याणां पाठकस्यैव वेदशास्त्रविचक्षणः धनमांसपरो दाता सौजन्यगुणभाजनः शिवकर्मरतो नित्यं शैव जनप्रियः आयुर्बहुव्यतीयाय तस्य धर्मं प्रकुर्वतः पुत्रस्तनवत् तस्य ऋतु स्यादफलः स्त्रिया तेन दुःखं कृतं नैव वस्तुज्ञानपरेण हि आत्मनस्तार्गस्ताप्तमा ह्यात्मनः पावनस्तथैत्येव मानसं धृत्वा दुःखं न कृतवां तदा सुदेहा तथा दुःखं सकार पुत्रसम्भवं नित्यं च स्वामिनं सा विप्रार्थयद्यत्न साधनि पुत्रोत्पादनहेतु स सर्वविद्याविशारदं सोऽपि स्त्रियं तदा भर्त्य किं पुत्रस्य करिष्यति कामातः पिता पुत्र को बन्धुश्च प्रियश्च कः सर्वं स्वार्थपरं देवी त्रैलोक्यां नात्र संशयः जानीहि त्वं विशेषेण बुद्ध्या शोकं न वै कुरु तस्मात् देवी त्वया दुःखं त्यजनीयं सुनिश्चितं नित्यं मह्यं त्वया नैव कथनीयं शुभव्रते एवं तां सन्निवार्यैव भगवद्धर्मतत्परः आसीत् परमसन्तुष्टो द्वन्द्वदुःखं समत्यजत कदाचित् च सुदेहा वै गेहे च सहवासिनः जगामप्रियगोष्ठ्यर्थं विवादस्तत्र सङ्गतः तत्पत्नी स्त्रीस्वभावा च भर्सिता सा तया तदा उक्ता चेत् दुरुक्त्या वै सुदेहा विप्रकामिनी पत्न्युवाच पुत्रिणे कथं गर्वं कुरुषे पुत्रिणी ह्यहं मद्धनं मोक्षते पुत्रो धनं ते कस्य भोक्ष्यते नूनं हरिष्यते राजा तुद्धनं नात्र संशयः धिक् त्वां ते धनं धिक्ते मानं हि बन्ध्यके वाच भर्षिता ताभिरिति सा गृहमागत्य दुःखिता स्वामिने कथयामास तदुक्तं सर्वमादरत ब्राह्मणोऽपि तदा दुःखं न चकार सुबुद्धिमान् कथितं कथितामेव यद्भावि तद्भवेत् प्रिये इत्येवं च तदा तेन ह्यस्वस्थापि पुनः न तदा सात्यज दुःखं ह्यग्रहं कृतवत् सुदेहो उवाच यथा तथा त्वया पुत्र सम्पाद्य प्रियोऽसि मे त्यक्षामि नान्यथाहं च देहं देहवृतां भरसुतवाच एवमुक्तं तया श्रुत्वा सुधर्मा ब्राह्मणोत्तमः शिवं सस्मार मनसा तदा ग्रहनिपीडितः अग्निरग्रे क्षिपत् पुष्पद्वयं विप्रोह्यतन्द्रितः मनसा दक्षिणं पुष्पं तन्मेने पुत्रकामदम् एकं कृत्वा पणं पत्नीमुवाच ब्राह्मणः स च अनयोरग्राह्यमेकं ते पुष्पं पुत्रफलाप्तै तया च मनसा धृत्वा पुत्रस्यैव भवेन् मम तदा च स्वामिना यच्च धृतं पुष्पं समेतु माम् इत्युक्त्वा च तया तत्र नमस्कृत्य शिवं तदा नत्वा चाग्निं पुनः प्रार्थ्यं गृहीतं पुष्पमेककम् स्वामिना चिन्तितं यच्च तद्गृहीतं तया न हि सुदेहया विमोहेन शिवसा सम्भवेन वे तद्दृष्ट्वा पुरुषस्यैव निःश्वासं पर्यमूतयते स्मृत्वा शिवपदाम्बोजमुवाच निजकामिनीं सुधर्मोवाच निर्मितं च स्वरेणैव कथं चैवान्यथा भवेत् आसां तेज प्रिये त्वं च परिचर्यं कुरु प्रभो इत्युक्त्वा तु स्वयं विप्र आसां परिविहाय च धर्मकार्यतः सोऽभूत्शङ्करध्यानतत्परः सा सुदेहाग्रहं नैव मुमोचात्मजकाम्यया प्रत्युवाच पतिं प्रेम्णा साञ्जलिर्नतमस्तका सुदेवाच मयि पुत्रो न चास्त्वन्यां पत्नीं कुरुमदाज्ञया तस्यां नूनं सुतस्यैव भविष्यति न संशयः सुत उवाच तदैव प्रार्थितो वै स ब्राह्मणः सैव सत्यमुवाच स्वप्रियं तां च सुदेहं धर्मतत्परः सुधर्मोवाच त्वदीयं च मदीयं च सर्वं दुःखं गतं ध्रुवं तस्मात् त्वं धर्मविघ्नं च प्रियमा कुरु साम्प्रतं सुत उवाच एतेवं वारितः सा च स्वमातुः पुत्रिकां तदा गृहमानीय भर्तारं मृडुत्वयेनामिदम् जगौ सुधर्मोवाच इदानीं वदसे त्वं च मत्प्रियेयं ततः पुनः पुत्रसुस्त यदा स्याद् वै तदा स्पर्धां करिष्यसि सुत उवाच इत्युक्ता तेन पतिना सा सुदेहा च तत्प्रिया पुनः प्राह करो बद्ध्वा सुधर्माणं पतिं द्विजा नाहं स्पर्धां भगिन्या वै करिष्येत द्विजसत्तम उपयच्छ स्वपुत्रार्थं मीमाज्ञापयामि च इत्येवं प्रार्थितः सोऽपि सुधर्मा प्रियया तया तु कुष्मां तं समुपायं तं विवाहविधिना द्विजा ततस्तां परिणीयात प्रार्थयामास तां द्विजः त्वदीयेयं कनिष्ठा सदा पोष्यानगे प्रिये उक्त्वैवं सतधर्मात्मा सुधर्मा सैव सत्तमः यथा योग्यं चकारासु धर्मसङ्ग्रहमात्मनः सा चापि
मातृपुत्रितां सखीव्रत पर्यवर्तत परित्यज्य विरोधमि पुपुसाहरितं प्रिया कनिष्ठा चैव या पत्नी स्वस्त्रानुज्ञामवाप्य च पार्थिवान् सचकारासु नित्यमेकोत्तरं शतं विधानपूर्वकं गुष्म सुपचारसमन्वितं कृत्वा तान् प्राक्षिपत् तत्र तडागे निकटस्थिते एवं नित्यं सचकार शिवपूजं स्वकामदां विसृज्य पुनरावह्य तत्सपर्यभिधानतः कुर्वन्त्या नित्यमेवं हि तस्या शङ्करपूजनं लक्षसङ्ख्यावधपूर्णा सर्वकामफलप्रद कृपया शङ्करस्यैव तस्य पुत्रवेदा यदा सुन्दरः सुभगस्तैव कल्याणगुणभाजन तं दृष्ट्वा परमप्रीतः स विप्रो धर्मवेत्तम अनासक्तसुखं वेदे ज्ञानधर्मपरायणः सुदेहा तावदस्यास्तु स्पर्धा मुग्रं चकारसा प्रथमं शीतलं तस्य हृदयमिह विषयसीवत् पुनः ततः परं च यज्जातं कुचितं कर्म दुःखदं सावधानेन मनसा श्रूयतां तन्मुनीश्वराजये श्रीशिवमहापुराणचतुर्थ्यां कोटिसंहितां कुस्मेश्वरमात्मे सुदेहा सुधर्मा चरितवर्णनं नाम द्वात्रिंशत्पारायण श्रीहरे नमः मन्दारमाला कुलितालकायै कपालमालाङ्गितशेखराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय यथा त्रयस्त्रिंशोत्सवसुतवाच पुत्रं दृष्ट्वा कनिष्ठाय ज्येष्ठा दुःखमुपागतं विरोधं सा चकारासु न सहन्ति च तत्सुखं सर्वे पुत्रप्रसूतिं तां प्रशंसुर्निरन्तरं तया तत्सह्यतेन स्म शिशोरूपादिकं तथा सुप्रियं तनयं तं च पितृसद्गुणभाजनं दृष्ट्वा भवत्तदा तस्य हृदयं तप्तमग्निमते तस्मिन्नन्तरे विप्राकन्यं दातुं समागताः विवाहं तस्य तत्रैव चकार विधिवत् च स सुधर्मा गुस्मया सारधमानन्दं परं गतः सर्वे सम्बन्धिनस्तस्य गुष्मायमानमा ददौः तं दृष्ट्वा सा सुतेहायि मनसि ज्वलिता तदा अत्यन्तं दुःखमापन्ना आहतास्मीति वादिनी सुधर्मा गृहमागत्य वधूपुत्रं विवाहितम् उत्साहं दर्शयामास प्रियाभ्यमर्चयन्निव अववद हर्षिता गुष्मा सुदेहा दुःखमागता न सहन्ते सुखं तत् दुःखं कृत्वा पतद्भुवि गुष्मा वदद वधूपुत्रौ तुदीयौ न मदीयकौ वधूपुत्रस्य तां प्रेत्या प्रसूं स्वश्रूममन्यत वार्ता प्रियं तां ज्येष्ठां च मेनेनैव कनिष्ठकम् तथापि सा तदा ज्येष्ठा स्वान्तरमलवती अभूत् एकस्मिन् दिवसे ज्येष्ठा सा सुदेहा च दुःखिनी हृदये संचिन्तेति दुःखशान्ति कथं भवेत् सुदेहोवाच मदीयो हृदयाग्निः स गुष्मानेत्रजलेन वै भविष्यति ध्रुवं शान्तो नान्यथा दुःखदेन हि अतोऽहं मारयाम्यद्य तत्पुत्रं प्रियवादिनम् अग्रे भाव्य भवेदेवं निश्चयः परमो मम सुतोवाच कदर्याणं विचारश्च कृत्यकृते भवन्न हि कठोरः प्रायसो विप्रासापत्नो भाव आत्मः एकस्मिन् दिवसे ज्येष्ठा सुप्तं पुत्रं वधूयुतं चिक्षेदे निशिताङ्गेषु गृहीत्वा छुरिकां च सा सर्वाङ्गं खण्डयामास रात्रौ गुष्मसुतस्य सा नीत्वा सरसि तत्रैवाक्षिपदधृप्ता महाबला यत्र क्षिप्तानि लिङ्गानि गुष्मया नित्यमेव हि तत्र क्षिप्त्वा समायाता सुस्वापसुखमागता प्रातश्चैव समुत्थाय गुष्मानित्यं तथा करोतु सुधर्मा च स्वयं श्रेष्ठो नित्यकर्म समाचरते एतस्मिन्नन्तरे सा च ज्येष्ठा कार्यं गृहस्य वै सकारानन्दसंयुक्ता सुशान्तहृदयानला प्रातःकाले समुत्थाय वधूः शय्यां विलोक्य सा रुद्राद्रां देहखण्डरयुक्तं दुःखमुपागता श्रोत्रुं निवेदयामास पुत्रस्ते च कुतो गतः शय्यां च रुद्राद्रां वै दृश्यन्ते देहखण्डकाः हातास्मि कृतं केन दुष्टं कर्म शुचिव्रते इत्युच्चार्य रुरोधाति विविधं तत्प्रिया च सा ज्येष्ठा दुःखं तदापन्ना हातास्मीति किलेति च बहिर्दुःखं चकारासु मनसा हर्षसंयुता गुष्मा चापि तथा तस्या बद्ध्वा दुःखं निशम्य सा रजचालव्रतात् तस्मात् नित्यप्रार्थिवपूजनात् मनस्तैवोत् सुखं नैव जातं तस्य मनगपि वार्तापि च तथैवासीत् यावद्व्रतविधिर्भवेत् मध्याह्ने पूजनान्ते च दृष्ट्वा शय्यां भयावहां तथापि न तथा किञ्चित् कृतं दुःखं हि गुष्मया येनैव चार्पितस्तायां रक्षा सवै रक्षां करिष्यति भक्तप्रियः सविख्यातः कालकालशतां गति यदि नो रक्षिता समूरीश्वर प्रभुरेकला मालाकारैवासौ यान्युङ्क्ते तान् वियुनक्ति च अद्य मे चिन्तया किं स्यादिति तत्त्वं विचार्य सा न चकार तथा दुःखं शिवे तैर्यं समागता पार्थिवास गृहीत्वा सा पूर्ववत् स्वस्थमानसा सम्पूर्णामान्युच्चरन्ति जगाम सरसस्तटे क्षिप्त्वा च पार्थिवस्तत्र परावर्तत सा यदा
तदा तडागस्तु दृश्यते स्म तटे यथा पुत्र उवाच मातरेहि मिलिष्यामि मृत्युं जीवितोऽधुना तव पुण्यप्रभावादि कृपया शङ्कर सविसुतवाच जीवितं तं सुतं दृष्ट्वा कुस्मासातये प्रसुरद्विजाः प्रविष्टाना भवत् तत्र दुःखितान यथा पुरा एतस्मिन् समये तत्र स्वाभिरासीत् शिवो द्रुतं ज्योतिरूपमये स सन्तुष्टः प्रतिवाचः शिव उवाच प्रसन्नोऽस्मि वरं ब्रूहि तुष्टया मारितो ययम् एनां समारयिष्यामि त्रिशूलेन वरानने सुतोवाच कुस्मात् तदा वरं बभ्रे सुप्रणम्य शिवं नता रक्षणीया त्वया नाथ सुदेहेयं स्वसा मम शिव उवाच अपकारकृतस्तस्यामुपकार कथं त्वया क्रियते हननीया च सुदेहा दुष्टकारिणी कुस्मवाच तव दर्शनमात्रेण पातकं नैव तिष्ठति इदानीं त्वां च वेदृष्ट्वा पापं भस्मतां व्रजते अपकारेषु यस्यैव उपकारं करोति च तस्य दर्शनमात्रेण पापं दूरतरं व्रजति ते श्रुतं मया देव भगवद्वाक्यमद्भुतं तस्मात् एवं कृतं येन क्रियतां च सदा शिवसुतवाच इत्युक्तस्तुतया तत्र प्रसन्नोत्यभवत् पुनः महेश्वर कृपा सिन्धुतामुचे भक्तवत्सल शिव उवाच अन्यद्वरं ब्रूहि कुस्मे ददामि च हितं तव त्वद्भक्त्या प्रसन्नोऽस्मि निर्विकारस्वभावतः सुत उवाच शोवाच तद्वचः श्रुत्वा यदि देववरस्वय लोकानां चैव रक्षार्थम् अत्र स्तेयं मदाख्यया तदुवाच शिवस्तत्र प्रसन्नो महेश्वर तस्येत्र तव नाम्नाहं घुस्मि साख्यः सुखप्रदा घुस्मि साख्यं सुप्रसिद्धं लिङ्गमेदायतां शुभम् इदं सरस्वलिङ्गानामालयं जायतां सदा तस्मात् शिवालयं नाम प्रसिद्धं भुवनत्रये सर्वकामप्रदं ह्यैतद्दर्शनात् स्यात् सदा नश्वरः तव वंशे सतं चैकं पुरुषा वदि सुव्रते ईदृशा पुत्रका श्रेष्ठा भविष्यति न संशयः सुस्त्रीकाः सुदनः सैव स्वायुष्याः विचक्षणाः विद्यावन्तो उदाराः भुक्तिमुक्तिफलाप्तैः शतमेकोत्तरं चैव भविष्यन्ति गुणाधिकाः ईदृशो वंशविस्तारो भविष्यति सुशोभनः श्रुत उवाच इत्युक्त्वा च शिवस्तत्र लिङ्गरूपो भवत् तदा कुस्मेश्वर नाम विख्यातः सरसैव शिवालयं सुधर्मा स च विकुस्मा च सुदेहा च समागता प्रदक्षिणं शिवस्यासु शतमेकोत्तरं ददुः पूजां कृत्वा महेश च मिलित्वा च परस्परं हित्वा चान्द्रमलं तत्र लेभीरे परमं सुखं पुत्रं दृष्ट्वा सुदेहा सा जीवितं लज्जिता भवति तौ क्षमाप्याचरदभिप्रानिदपापापहं व्रतं कुस्मे साक्यमिदं लिङ्गमित्थं जातं मुनीश्वर तद्दृष्ट्वा पूजयित्वा हि सुखं संवर्धते सदा इति वचसमाख्याता ज्योतिर्लिङ्गावली मया द्वादशप्रमिता सर्वकामदा भुक्तिमुक्तिदा एतज्ज्योतिर्लिङ्गकथां यः पठेत् तुर्यात् विमुच्यते सर्वपापेभ्यो भुक्तिमुक्तिं च विन्दति जय श्री जय श्री शिवमहापुराणे चतुर्थ्यां कोटिसंहितां घुस्मे सज्योतिर्लिङ्गोत्पत्ति महात्म्यव्रणं नाम त्रयस्त्रिंशपारायण श्रीहरे नमः मन्दारमालाकुलितालकायै कपालमालाङ्कितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय यथा चतुस्त्रिंशोत्सवव्यासोवाच इति श्रुत्वा वचस्तस्य सुतस्य समूनीश्वराः समूचुस्तं सुप्रशस्य समूचुस्तं सुप्रशस्य लोकानमितकाम्य ऋषयोचुः श्रुतः सर्वं विजानासि तथा पृच्छामहे वयं हरीश्वरस्य लिङ्गस्य महिमानं वद प्रभुचक्रं सुदर्शनं प्राप्तं विष्णुनेति श्रुतं पुरा तदाराधनतस्तात् तत्कथां च विशेषतः श्रुतोवाच श्रेतां च ऋषे श्रेष्ठा हरीश्वरकथा शुभा यथा सुदर्शनं लब्धं विष्णुना शङ्करात् पुरा कश्चित् समयदैत्या सञ्जातबलवत्तरा लोकांसि पीडयामासुरधर्मं रूपं च चक्रिरे ते देवा पीडिता दैत्यर्महाबलपराक्रमे स्वं दुःखं कथयामासुर विष्णुं निर्जररक्षकं देवावचुः कृपां कुर्म प्रभो त्वं च दैत्यैः सम्पीडिता वृषं कुत्र यामस्य किं कुर्म शरण्यं त्वां समाश्रिता सुत उवाच इत्येवं वचनं श्रुत्वा देवानां दुःखितात्मनां स्मृत्वा शिवपदाम्बोधं विष्णुवचनमब्रवीत् विष्णुरुवाच करिष्यामि च वः कार्यमाराध्य गिरिशं सुरा बलिष्ठा सद्रभो हेते विजेतव्यप्रयत्नः सुत उवाच इत्युक्तास्ति सुराः सर्वे विष्णुना प्रभो विष्णुना मत्वा दैत्यान् हतान् दुष्टान् ययुर्धाम स्वकं सुखं विष्णुरप्यमराणां तु जयार्थमभवत् शिवं सर्वामराणामधिपं सर्वसाक्षिणमभ्यं गत्वा कैलासनिकटे तपस्तेभ्य हरिः स्वयं कृत्वा कुण्डं तु संस्थाप्य दातवेदसमग्रत पार्थिवेन विधानेन मन्त्रेणानविधैरपि स्तोत्रैश्चैवाप्यनेकैश्च गिरिशं चाभवज्जन मुदा कमलैः सरस्वजातरे मानसाख्यान् मुनीश्वरः बद्ध्वा चैवासनं तत्र न च चाल हरिः स्वयं प्रसादापदि चैवात्र स्तेयं वै सर्वथा मया इत्येवं निश्चयं कृत्वा समानर्थ शिवं हरिः यदा नैव हरस्तुष्टो बभूव हरये द्विजाः तदा स भगवान् विष्णुर्विचारे तत्परो भवति विचारे स्वमनसि सेवनं बहुधा कृतं तथापि न हरस्तुष्टो बभूव
सुबोतिकरः प्रभु तथा सुविस्मृतो विष्णुर्भक्त्या परमयानुतः सहस्रनाम विवृत्या तुष्टाभ परमेश्वरं प्रत्येकं कमलं तस्मै नाम मन्त्रमुदीर्य च पूजयामास वै शम्भुं शरणागतवत्सलं परीक्षार्थं विष्णुभक्तेस्तदा वै शङ्करेण कमलानां सहस्राक्तो सैरतमेकं च नीरदं न ज्ञातं विष्णुना तच्च मायाकारणमद्भुतं न्यूनं तच्चापि संज्ञाय तदन्वेषण तत्परः भवराम सकलां पृथिवीं तत्प्रेते सुदृढव्रतः तदा प्राप्य विशुद्धात्मा नेत्रमयीकमुदाहरते तं दृष्ट्वा स प्रसन्नो भूत् शङ्करः सर्वदुःखः आविर्बभूव तत्रैव जगादवचनं हरिं शिव उवाच प्रसन्नोऽस्मि हरे तुभ्यं वरं ब्रूहि यथेप्सितं मनोविलसितं तद्विनादेयं विद्यते तव श्रुतोवाच तत्रोत्तसमुवचनं केशवप्रतमानसः महार्षसमापन्नो ह्यः ब्रवीत् साञ्जलिः शिवं विष्णुरुवाच वाच्यं किमेतदग्रे वै हन्तर्यामि त्वमास्थितः तथापि कथतेनाथ तव शासनगौरवदत्यैश्च पीडितं विश्वं सुखं नूनं सदाशिव दैत्यानान्तो मम स्वामिनो स्वायुधं न प्रवर्तते किं करोमि क्व गच्छामि नान्यो मे रक्षकः परः अतोऽहं परमेशान शरणं त्वां समागतः श्रुतवाच इत्युक्त्वा च नमस्कृत्य शिवाय परमात्मने स्थितस्तैवाग्रतः सम्भो स्वयं च पुरुपीडितः इति श्रुत्वा वचो विष्णुदेव महेश्वर ददौ तस्मै स्वकं चक्रं ते दुराशिं सुदर्शनं तत्प्राप्य भगवान् विष्णु दैत्यं स्थान् बलवत्तरान् जगान तेन चक्रेण द्रुतं सर्वान् विनाश्रमं जगत्स्वास्थ्यं परं लेवे बभूवु सुखिनः सुरा सुप्रैतस्वायुधं प्राप्य हरिराशिनमान् सुखी ऋषयवचुः किं तन्नाम सहस्रं मयि कथय त्वं हि साङ्करं येन तुष्टो ददौ चक्रं हरे समहेश्वर तन्मात्म्यं मम ब्रूहि शिव संवादपूर्वकं कृपालुत्तं च सम्मुरै विष्णुपर्यथा तथं व्यासोवाच इति ते सम्मतः श्रुत्वा मुनिनां भावितात्मनं स्मृत्वा शिवपदाम्बोधं सुतो वचनमब्रवीत् जय श्री शिवमहाप्राणे चतुर्थ्यां कोटिरुद्रसमेतां विष्णुसुदर्शन चक्रलाभवर्णनं नाम चतुर्थीं पारायण हरे नमः मंदारमाला कुलितालकाय कपालमालाङ्गितशेखराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय अथ पञ्चत्रिंशोत्सवः शिवसहस्रनाम स्तोत्रं श्रुतोवाच सुरेताम्बुरिशे श्रेष्ठा येन तुष्टभयेश्वर तदाहं कथयाम्यद्य शैवं नाम सहस्रकं श्रीविष्णुरुवाच शिवो हरो मृडो रुद्रः पुष्कर पुष्पलोचनः अर्थिगम्यः सदाचार सर्व शम्भुर्महेश्वर चन्द्रापीडचन्द्रमौलिर्विश्वं विश्वम्भरेश्वरः वेदान्तसारसन्दोह कपालिनीललोहित ध्यानाधारो परिच्छेदो गौरीरे भरतमय गणेश्वर अष्टमूर्ति विश्वमूर्ति श्रीवर्ग स्वर्गसाधन ज्ञानगम्यो दृढ प्रज्ञो देवदेवस्त्रलोचनः वामदेव महादेव पटुपरिवृढो दृढः विश्वरूप विरूपाक्षो भागी स शुचिसत्तमः सर्वप्रमाणसम्वादे वृषाङ्कुवृषवाहन ईशः पिनाकी खड्वाङ्गी चित्रवेशश्चिरन्तनः तमोहरो महायोगी गुप्ता ब्रह्मा चतुर्जटिः कालकालकृतिवासा सुभगः प्रणवात्मकः उन्नद्रः पुरुषो जुष्यो दुर्वासा पुरुषासनः दिव्यायुधः स्कन्दगुरु परमेष्टि परात्पर अनादिमध्यनिधनो गिरीशो गिरिजाधवः कुबेरबन्धु श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेद्यः कुदण्डी नीलकण्ठ परस्वती विशालाक्ष मृगव्याधः सुरेश सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रविते उग्रः पशुपतिस्तार्क्ष्यः प्रियभक्तपरन्तमः दाता दया करो दक्ष कपर्दी कामशासनः श्मशाननिलयः सूक्ष्म श्मशानस्तमहेश्वर लोककर्ता मृगपत्र महाकर्ता महंसदिः उत्तरगोपत्रे गुप्ता ज्ञानगम्य पुरातन नीति सुनीति शुद्धात्मा सोम सोमरतः सुखी सोमपोमृतपः सौम्यो महातेज महाद्युति तेजोमयो नमयस्तसुधापतिः अजातशत्रुरालोक सम्भाव्यो अव्यवाहन लोककरो वेदकर सूत्रकार सनातन महर्षि कपिलाचार्य विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्वृदेव स्वस्तिः श्रुतिकृतस्तुतिः ता त्रिधामधामकर सर्वगः सर्वगोचरः ब्रह्मश्रेक विश्वश्रेक सर्गः कर्णिकार प्रिया कवि विशाखो विशाखो गोशाख शिवो भीषगनुत्तमः गंगाप्लवोदको भव्य पुष्कलस्थपतिः स्थिरः विजितात्म विधेयात्म भूतवाहन सारथि सगणो गणकायस्त सुकृति सिन्न संशय कामदेव कामपालो भस्मधूलित विग्रह का भस्मप्रियो भस्मसायी कामिकान्तकृतागम समावृतो निवृत्तात्मा धर्मपुञ्ज सदाशिव अकल्नमसस्तुर्बाहुर्दुरावासो दुरासदः दुर्लभो दुर्गमो दुर्गा सर्वायुधविशारदः अध्यात्मयोगनिलय सुतन्तुस्तन्तुवर्धनः
शुभाङ्गुलोकसारङ्गो जगदीशो जनार्दन भस्मशुद्धिकरो मेरुरुदस्विस्तविग्रह असाध्य साधु साध्य च भृत्यमर्कटरूपधृहिरण्यरेत पौराणो रिपुजीवहरो बलिः महारथो महागर्त सिद्धवृन्दारमन्दितः व्याघ्रचरमाम्बरो व्याली महाभूतमहानिधि अमृता सोमृतवपुः पाञ्चजन्यप्रवन्दन पञ्चविंशतितत्त्वस्थ पारिजातपरावरः सुलभः सुब्रतः सूरो ब्रह्मवेदनिधिर्निधि वर्णाश्रमगुरुर्वर्णि शत्रुजित् शत्रुतापनः आश्रमचपणश्यामो ज्ञानवान् चलेश्वरः प्रमाणभूतदुर्गेय सुपर्णवायुवाहन धनुर्धरो धनुर्वेदो गुणरात्रगुणाकरः सत्यः सत्यपरो दीनो धर्माङ्गो धर्मसाधनः अनन्तदृष्टिरानन्दो दण्डोदमयितादमः अभिवाद्य महामायो विश्वकर्मविशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेश प्रच्छन्नो जितकामोचितप्रियः कल्याणप्रकृतिकल्प सर्वलोकप्रजापतिः तारस्वी तारको धीमान् प्रधान प्रौरभ्यय लोकपालोन्तरितात्मा कल्पादिकर्मलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियताश्रयः चन्द्रसूर्यशनिः केतुर्वराङ्गो विद्रुमच्छविः भक्तिवश्य परब्रह्म मृगबाणार्पणो नगः अद्रिरद्र्यालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मङ्गल्यो मङ्गलावृतः महातपतिर्गतपस्तभिष्टस्तविरो ध्रुवः संवत्सरो व्याप्ति प्रमाणं परमं तपः संवत्सरकरो मन्त्रं प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धो महारेत महाबलः योगी योग्यो महातेजः सिद्धिः सर्वाधिरग्रहः वसुर्वसुमनः सत्य सर्वपापहरो हरः सुकीर्तिर्शोभनः श्रीमन् वेदाङ्गो वेदविन्मुनि प्राजिष्णुर्बोधनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्तप्रतापवान् कमण्डलुधरो धनु अवाङ्मनसगोचरः अतीन्द्रियो महामाया सर्वाभास चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाभद्रमहावीर्यो भूतचारी पुरन्दरः निशाचरप्रेतचारी स महाशक्तिर्महाद्युतिः अनिर्देश बभो श्रीमान् सर्वाचार्य मनोगतिः बहुश्रुतो महामायो नियतात्मा ध्रुवो ध्रुवः ओजस्तेजो द्युतिधरो जनकः सर्वशासनः नृत्यप्रियो नृत्य प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मंत्र समान सार संप्लवः युगाधिकृत्युगावरतो गंभीरो वृषवाहन इष्टो विशिष्ट शिष्टेष्ट सुलभ सारशोधन तीर्थरूपस्तीर्थनाम तीर्थदृश्य सुतीर्थदा अपामनिधिरधिष्ठान दुर्दयोदय कालविद प्रतिष्ठित प्रमाणज्ञो हिरण्यकवचो हरि विमोचन सुरगणो विद्येषु बिंदु संश्रयः बालरूपो बलनमतो विकर्ता गहनो गुह करणं कारणं कर्ता सर्वबन्ध विमोचनः व्यवसाय व्यवस्थान स्थान जगदादिजा गुरुतो ललितो भेदो भावात्मात्मनि संस्थितः वीरेश्वर वीरभद्रो वीरासन विधिर्विराट वीरचूडामणिर्वेता चिदानन्दो नदीधरः आज्ञाधारस्त्रिशूली च विविष्ट शिवालयः बालकिल्यो महाचापस्तिग्मां सुरभिबधिरः खगः अभिराम सुशरण सुब्रह्मण्य सुधापतिः भगवान् कौशिको गोमान् वीररामः सर्वसाधनः ललाटाक्ष विश्वदेहः सारसंसारचक्रवृत अमोघदण्डो मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थ परोमायी सम्बरो व्याघ्रलोचन रुचिर्विरिञ्चेश्वरबन्धुर्वाचस्पतिरहर्पतिः रविर्विरोचन स्कन्द शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तिश्च सानुरागपरञ्जय कैलासाधिपतिः कान्तः सवितारविलोचनः विद्वत्तमो वीतभयो विश्वभरता निवारितः नित्यो नियत कल्याण पुण्यश्रवण कीर्तन दुरश्रवा विश्वसहो धियो दुष्स्वप्ननाशनः उत्तारणो दुष्कृतिः विज्ञो दुस्सहो भवः अनादिर्भुर्भुवो लक्ष्मी किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुद्राङ्गदः जननो जन्मादि प्रीतिमान्नितिमान्धवः वसिष्ठः कश्यपो भानुर्भीमो भीमपराक्रम प्रणवः सत्पथाचारो महाकोशो महाधन जन्माधिप महादेव महासकलागमपारगः जन्माधिप महादेव सकलागमपारगः तत्त्वं तत्त्वविदेकात्मा विभुर्विश्वविभूषणः ऋषिर्ब्राह्मण ईश्वर्य जन्ममृत्युधरातिगः पञ्चयज्ञसमुदपत्रे विश्वेशो विमनोदयः आत्मयोनिरनाद्यन्तो भक्तलो भक्तलोकधृक् गायत्रीवल्लभ प्रांसुर विश्वावास प्रभाकर शिशुरगिरिरतः सम्राट सुषेण सुरशत्रुः अमोघोरिष्टनेमिष कुमुदो विगतज्वरः स्वयं ज्योतिस्तनुर्ज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलः श्मश्रुरभालनेत्रस्त्रयी तनु ज्ञानस्कन्दो महानेत्र विश्वपतिरुपप्लवः भगो विवस्वानादित्यो योगपारो दिवस्पति कल्याणगुणनामा च पापः पुण्यदर्शन उदारकृतरुद्योगी सद्योगी सदसन्मयः
नक्षत्रमालिनो नाकेश स्वादिष्टानपदाश्रय पवित्रपापहारी च मणिपूर्णभो गतिः हृत्पुण्डरीकमासीन शक्रशान्तवृषा कविः उष्णुगृहपतिः कृष्ण समरतोऽनर्थनाशनः अधर्मशत्रुरज्ञेयः पुरुहूता पुरुश्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्हितैषी सुगतः कुमारकुशलागमः हिरण्यवरुणज्योतिष्मान्नाना भूतरतो ध्वनि अरागुणयनाध्यक्षो विश्वामित्रोधनेश्वरः ब्रह्मज्योतिर्वसुधाम महाज्योतिरनुत्तमः मातामहुमातरेश्वनभस्वानगहारधृक् पुलस्त्या पुलहोगस्तु धातुकर्ण्य पराशरा निरावरण निर्वारो वैरञ्चो विष्टरस्रवा आत्मभूरनिरुद्धोत्रये ज्ञानमूर्तिर्महायसा लोकवीराग्रणिर्वीर सन्नसत्यपराक्रम व्यालकल्पो महाकल्प कल्पवृक्षकलाधरः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोन्नतः आयुशब्दपत्रे वेगी प्लवनसिकी सारथि असंश्रेष्ठोतिथिः शक्र प्रमाथि पादपासन बहुस्रवाः व्यवाह प्रतप्त विश्वबोधन जप्योदरादिशमनो लोहितात्मा तनूनपात बृहदस्यो नभो योनि सुप्रतीकस्तमिस्रः निदाघस्तपनो मेघः सूक्ष्मपरपुरञ्जयः सुखानिरसुनिष्पन्न सुरभिशिशिरात्मकः वसन्तो माधवो ग्रीष्मो नवस्यो बीजवाहन अङ्गिरगुरुरात्रेयो विमलो विश्ववाहनः पावनः सुमत्रविद्वांसत्रैविद्यो वरवाहन मनोबुद्धिरहङ्कार चित्रज्ञचित्रपालकः जमदग्निर्बलनिधिर् विगालो विश्वगालभः अघोरुनुतरो यज्ञश्रेष्ठो निःश्रेयसप्रदः शैलोकगणकुन्दावो दानवारीररिन्दमः रजनीजनकस्तारुर्निशल्यो लोकशल्यदृक् चतुर्वेदश्चतुर्भाव चतुरप्रियः आम्नायोत समम्नाय स्त्रितदेव शिवालयः बहुरूप महारूप सर्वरूप सराचरः न्यायनिर्मायको न्यायी न्यायगम्यो निरञ्जनः सहस्रमूर्तदेवेन्द्र सर्वसहस्रप्रबन्धनः मुंडो विरूपो विक्रांतो दंडितांतो गुणोत्तमः पिंगलाक्षो धनाध्यक्षो नीलग्रीवनिरामयः सहस्रभाव सर्वेश शरण्य सर्वलोकदृक् पद्मासन परम ज्योति पारंपर्य फलप्रद पद्मगर्भ महागर्भो विश्वगर्भ विचक्षण परावरज्ञो वरदो वरण्यस महास्वर देवासुर गुरुर्देवो देवासुर नमस्कृत देवासुर महामित्रो देवासुर महेश्वर देवासुरेश्वरो देव्यो महासुर महाश्रय देवदेवमयो चिन्तो देवदेवात्मसम्भव सद्योनिरासुरव्याघ्रो देवसिंहो शिवाकर विबुधाग्र सरश्रेष्ठ सर्वदेवोत्तमोत्तम शिवा ज्ञानरतः श्रीमन् श्रीकी श्रेय पर्वत प्रिय वज्रस सिद्धखड्गो नारसिंहनिपातन ब्रह्मचारी लोकचारी धर्मचारी धनाधिप नन्दिनन्दीश्वरो अनन्तो नग्नव्रतधर सुधे लिंगाध्यक्षुराध्यक्षो योगाध्यक्षुगावः स्वधर्मा स्वरगतः स्वर्गस्वरमय स्वनः बाणाध्यक्षो वेदकर्ता धर्मकृत धर्मसम्भव धम्मो लोभोऽर्थवेत्सम्मो सर्वभूतमहेश्वर श्मशान निलयस्रक्ष सेतुरप्रतिमाकृतिः लोकोत्तरा स्फुटा लोकस्त्रम्भको नागभूषण अंधकारिणमखद्वैसे विष्णुकन्धरपातन हीनदोषोक्षय गुणो दक्षारी पूषदन्तविधे दुर्जटी खण्डपरशु सकलो निष्कलो नगः अकाल सकलाधार पाण्डुराभो मृडो नटः पुरुडपुरैता पुण्य सुकुमार सुलोचनः सामगेय प्रियो क्रूर पुण्यकृतेन नामया मनोदवस्थिरकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुव्रत सद्गतिः सत्कृतिः सिद्धि सज्जाति खलकण्टकः कलाधरो महाकाल भूत सत्यपरायण लोककल्याणकर्ता च लोकोत्तर सुखालय चंद्र संजीवन शास्ता लोकगुण महादीप लोकमंद्र लोकनाथ कृतज्ञ कृतिभूषण अनपायोक्षर कांत सर्वशास्त्रतामर तेजोमय द्वितीधरो लोकानामग्रणे रणु शुचिस्मिता प्रसन्नात्मा दुर्जयो दुरते क्रम ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वर तुम्बवीडो महाकोपो विशोकः सुखनाथनः त्रिलोके सा सर्वशुद्धिरदोक्षदः अव्यक्तलक्षणोदेव व्यक्ताव्यक्तविसाम्पति वरशीलो वरगुणः सारो मानधनुमयः ब्रह्मविष्णुप्रदापालो हंसगतिर्भयः भेदाविधा तथाता च स्रष्टा हरता चतुर्मुखः कैलासशिखिरावासी सर्वावासी सदागति हिरण्यगर्भद्रोहिणो भूतपालोऽथ भूपति सद्योगी वियोग विधियोगी वरदो ब्राह्मण प्रिय देवप्रियो देवनाथो देवज्ञो देवचिन्तकः भीषमाख्यो विशालाख्यो वृषदो वृषवर्धनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रव दर्पः दर्पदो दृप्तः सर्वतो परिवर्तकः सहस्रार्चिस्निग्ध प्रकृतिदक्षिणः भूतभव्य भवन्नाथ प्रभवो भूतिनाशन अर्थोनर्थ
सत्त्वमहाकोशपरकार्यैकपण्डितः निष्कण्टककृतानन्दो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्विकः सत्यकृतिस्नेहगुणागमः अकम्पितो गुणग्राही नैकात्मनैककर्मकृतः सुप्रीताः सुमुखः सुष्म सुकरो दक्षिणानिलः नन्दे स्कन्दधरो धुर्यः प्रकटः वृत्तिवर्धनः अपराजितः सर्वसत्त्वो गोविन्दः सत्त्ववाहनः अधृतः स्वधृतः सिद्धः पूतमूर्तिर्यशोधनः वराहः शृङ्गधृक्शृङ्गी बलवानेकनायकः श्रुतिप्रकाशश्रुतिमानेकः बन्धुरनेककृते श्रीवत्सल शिवारम्भ शान्तभद्रसमो यशः भूयुषयो भूषणो भूतकृतभूतभावनः अकम्पो भक्तिकायस्तु कालः निललोहितः सत्यव्रतमहात्यागी नित्यशान्तिपरायणः परार्थवृत्तिवरदो विरक्तस्तु विशारदः शुभदः शुभकर्ता च शुभनाम शुभः स्वयम् अनर्थितो गुणः साक्षीयकर्ता कनकप्रभः स्वभाव भद्रमध्यस्थ शत्रुघ्नो विघ्ननाशकृते शिखण्डिकवची शूली जटिमुण्डी च कुण्डली अमृत्यु सर्वदृक्सीमस्ति दुराश्रमहामणि असङ्ख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदभ्येद्यश्चैव वियोगात्मा परावरमुनीश्वर अनुत्तम दुरादर्शो मधुरप्रियदर्शनः सुरेश शरणं सर्वं शब्दब्रह्म सतां गतिः कालपक्षः कालपक्षः कालकाल कङ्कणीकृतवासुकीः महेश्वासो महेभरता निष्कलङ्को विशृङ्खलः द्युमणिस्तरणिर्धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः समृतः स्तुत्यो व्यूढोरस्कुमहाभुजः सर्वयोनिरातङ्को नारायणप्रिय निर्लेपो निष्प्रपञ्चात्मा निर्व्यङ्गो व्यङ्गनासनः स्तभ्यः स्तवप्रियः वस्तुतः व्यासमूर्तिर्निरङ्कुशः निरबध्यमयोपायो विद्याराशिरसः प्रिय प्रशान्तबुद्धिरक्षुण्डः सङ्ग्रही नित्यसुन्दरः वैयाग्रधुर्युधात्री स साकल्य सरवरीपतिः परमार्थगुरुर्दत्तः सूरीराश्रितवत्सलः सोमो रसज्ञोरसदः सर्वसत्त्वबलम्बनः एवं नाम्नं सहस्रेण तुष्टा वैहिरहरं हरिः प्रार्थयामास सम्मुवै पूजयामास पङ्कजे ततः स कौतुकं समुचकार सरितं द्विजा महदभूतं सुखकरं तदेव श्रुतादरजये श्री शिवमहापुराणचतुर्थ्यां कोटिरुद्रसमितां शिवसहस्रनामवर्णं नाम पञ्चत्रिंशपारायण श्रीहरे नमः मन्दारमाला कुलितालकायै कपालमालाङ्गितशेखराय देव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय। अथ षट्त्रिंशोत्सवसुतवाच श्रुत्वा विष्णुकृतं दिव्यं परिणाम विभूषितं सहस्रनाम स्वस्तोत्रं प्रसन्नो भुवन्महेश्वर परीक्षार्थमरेरीश कमलेश्वरेश्वर गोपयामास कमलं तदैकमनेश्वर पङ्कजेषु तथा तेषु सहस्रैषु बभूवस न्यूनमेकं तदा विष्णुर्विह्वल शिवभूधने हृदा विचारितं तेन कुतो वै कमलं गतं यातं यातु सुखेनैव मन्नेत्रं कमलं न किं ज्ञात्वैति नेत्रमुद्रयित्य सर्वसत्त्वाबलं मनात् पूजयामास भावेन स्तवयामास तेन ततस्तु तमथो दृष्ट्वा तथा भूतं हरिं मामेति व्याहरण्येव प्रादुरासु जगद्गुरुः तस्मादव ततारासु मण्डलात् पार्थिवस्य च प्रतिष्ठितस्य हरिणा स्वलिङ्गस्य महेश्वर यथोक्तरूपेण समं ते दुराशिसमुत्थितं नमस्कृत्य पुरं स्थित्वा सतुष्टा भविष्ये सदा तदा प्राह महादेव प्रसन्नः प्रहसन्निव सम्प्रेक्ष्य कृपया विष्णुं कृताञ्जलिरेपुटं स्थितं शङ्कर उवाच ज्ञातं मयेदं सकलं तव चित्तेप्सितं हरे देवकार्यविशेषेण देवकार्यरतात्मना देवकार्यसिद्ध्यर्थं दैत्यनाशाय सहस्रमं सुदर्शनाख्यं चक्रं च ददामि तव शोभनं यद्रूपं भवतादृष्टं सर्वलोकसुगाभं हिताय तव देवे स धृतं भावय तद्ध्रुवं रणाजरे स्मृतं तद्वै देवानं दुःखनाशनम् इदं चक्रमिदं रूपम् इदं नाम सहस्रकम् ये शृण्वन्ति सदा भक्तः सिद्धिः स्यादनपायिनी कामानां सकलानां च प्रसादान् मम सुव्रतः श्रुतोवाच एवमुक्त्वा ददौ चक्रं सूर्यायुतसमभ्रमं सुदर्शनं सुपादोत्थं सर्वशत्रुविनाशनं विष्णुसापि सुसंस्कृत्य जग्राहोदाङ्मुखस्तदा नमस्कृत्य महादेवं विष्णुपत्रमब्रवीत् विष्णुरुवाच श्रुदेव मया देयं पठनीयं च वै च किं प्रभु दुःखानां नाशनार्थं हि वदत्वं लोकशङ्करसुतोवाच इति पृष्ठः तदा तेन सन्तुष्टस्तु शिवो ब्रवीत् प्रसन्नमानसो भूत्वा विष्णुदेव सहस्रकं शिव उवाच रूपं देयं हरे मे सर्वानर्थप्रशान्ते अनेकदुःखनाशार्थं पठनाम सहस्रकं धार्यं चक्रं सदामि सर्वाभीष्टस्य सिद्धये त्वया विष्णुं प्रयत्नेन सर्वचक्रवरं द्विदम् अन्ये च ये पाठयिष्यन्ति नित्यशः तेषां दुःखं न स्वप्नेऽपि जायते नात्र संशयः राज्ञां च
संकटे प्राप्ते सदा वृत्तिं सरेद्यथा साङ्गं च विधि संयुक्तं कल्याणं लभते नरः रोगनाशकरं हेतद् विद्याविदितदमुत्तमं सर्वकामप्रदं पुण्यं शिवभक्तिप्रदं सदा यदुद्दिश्य फलं श्रेष्ठं पठिष्यन्ते नराः क्रिया लप्स्यन्ते नात्र संलेहः फलं तत् सत्यमुत्तमं यस्य प्रातसमुत्थाय पूजां कृत्वमधिकं पठते मदसमक्षं वै नित्यं सिद्धिर्न दूरतः अयि किं स्थितिमाप्नोति निखिलां सर्वकामिकम् अन्ते सायुज्यमुक्तिं वै प्राप्नोति यत्र न संशयः सुतोवाच एवमुक्त्वा तथा विष्णुं शङ्करप्रीतमानसः उपस्पृशकराभ्यां तामुवाच गिरिशः पुनः शिववाच वरदुश्रीसुरा सहित वरन्मृणुयतान् भक्त्या वशीकृतो नूनं स्तवेनानेन सुब्रतः सुतोवाच इत्युक्तदेवदेवेन देवदेवं प्रणम्य तं सुप्रसन्नकरो विष्णुसान्द्रवाक्यमं ब्रवीति विष्णुर्वाच यथेदानीं कृपानाद क्रियते तान्यदा परा कार्या चैव चरण कृपालुत्वा त्वया प्रभु त्वयिक भक्तिर्महादेव प्रसीद परमुत्तमं नान्यमिच्छामि भक्तानां मार्तयो नैव यत्प्रभु सुतोवाच तत्रुतवत्रं तस्य दयावान् सुतरां भवः परस्पर सतसङ्गं मयि प्राहसीतां सुशेखरः शिववाच मयि भक्तिसदा ते तु हरे स्यादनपायिनी सदा बन्धस्य पूज्य स लोके भवसुरैरपि विश्वं मरति ते नाम सर्वपापहरं वरं भविष्यति न सन्देहो मत्प्रसादात् सुरोत्तमः सुतोवाच इत्युक्तान्तर्दधे रुद्र सर्वदेवेश्वरः प्रभु पश्यतस्तस्य विश्वसु तत्रैव मुनीश्वरः जनार्दनोऽपि भगवान् वचनान् शङ्करस्य च प्राप्य चक्रं शुभं तद्वे जहर्षाति स्वचैतसि कृत्वा ध्यानं तत्सम्मो सूत्रमेतन्निरन्तरं पाठाध्यापयामास भक्तेभ्यस्तदुपादिशते इति पृष्टं मया ख्यातं श्रुतं पापहारकम् अतः परं च किं श्रेष्ठा प्रश्नमीक्षत वै पुनः जय श्री सिंहप्राणि चतुर्थं कोटिसंहितां शिवसहस्रनामस्तोत्रं फलवर्णनं नाम षट्त्रिंशत्पारायण श्रीहरे नमः मन्दारमाला कुलितालकायै कपालमालङ्कृतशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय मन्दारमाला कुलितालकायै कपालमालाङ्कृतशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय साम्ब सदाशिव भगवान को जय हो पुराण पुरुषोत्तम भगवान को जय हो जय जय श्री राम।